इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। राष्ट्रपति पदासीनया द्रौपदी मुर्मू इत्यनया पर्यावरणं प्रति जागरूकतायै संवेदनशीला जीवनशैली स्वीकरणीयेति सबलं प्रतिपादिता। छत्तीसगढ़ राज्यस्य सुकमा जनपदे सुरक्षाबलैः सह संघर्षे न्यूनातिन्यूनं 17 माओवादिनः मारिताः। इसरो इत्यनेन संघटनेन स्वकीये 300 मिलीन्यूटन स्टेशनरी प्लाज्मा थ्रस्टर इत्येतस्मिन् सहस्रहोरायाः जीवन परीक्षणस्य सफल समापनस्य घोषणा कृतास्ति। म्यांमारदेशे भूकम्पीय दुर्घटनायां मृतकानां संख्या सहस्राधिका जातास्ति। भारतेन भूकम्प प्रभावित देशाय अस्मै मानवीय सहायता सम्प्रेषिता। अपि च आईपीएल क्रिकेट मालिकायां गुजरात टाइटन्स दलस्य संघर्षः अद्य सन्ध्यायाम् अहमदाबाद नगरे मुम्बई इंडियन्स दलेन सह भविष्यति। अथ वार्ताः विस्तरेण। राष्ट्रपति पदासीनया द्रौपदी मुर्मू इत्यनया उक्तं यत् जागरूकताधारितया निरन्तर सक्रियतया च समेषां सामूहिक प्रयासैः एव पर्यावरणस्य संरक्षणं तस्य संवर्धनं च सम्भवमस्तीति। राष्ट्रपतिना नवदिल्ल्याः विज्ञानभवने राष्ट्रिय पर्यावरण सम्मेलनस्य उद्घाटनं कुर्वत्या इदमुक्तम्। राष्ट्रिय हरिताधिकरणेन द्विदिवसीयस्यास्य सम्मेलनस्य आयोजनं कृतमस्ति। राष्ट्रपतिना उक्तं यत् भावि सन्ततिभ्यः स्वच्छ वातावरणं न्यासत्वेन दानम् अस्माकं कर्तव्यमस्ति। स्वच्छ पर्यावरण हमारा दैनिक जीवन और स्वास्थ्य के लिए कितना जरूरी है, ये हम सब जानते हैं। धूल और धुएं होने वाले वायु प्रदूषण का फेफड़ों पर बुरा असर पड़ता है। अनेक अध्ययन ये बताते हैं कि वायु प्रदूषण से लाइफ एक्सपेक्टेंसी पर विपरीत प्रभाव पड़ता है। पर्यावरण की स्वच्छता के लिए हर संभव प्रयास करके ही हम सब स्वस्थ और समृद्ध भारत का निर्माण कर सकते हैं। राष्ट्रपतिना पर्यावरण संरक्षणाय पर्यावरणानुकूला संवेदनशीला च जीवनशैली स्वीकरणीया इति प्रतिपादिता। अवसरेऽस्मिन् केन्द्रीय पर्यावरण मन्त्रिणा भूपेन्द्र यादवेन उक्तं यत् भारतम् अल्पकार्बन युतायां प्रौद्योगिक्यां नवाचारस्य वर्धापनदिशि एकाग्रमस्तीति। तेनोक्तं यत् भारतं विश्वस्मिन् ऊर्जोत्पादन क्षेत्रे तृतीयं बृहत्तमं राष्ट्रमस्तीति। छत्तीसगढ़ राज्ये बस्तर संभागस्य सुकमा जनपदेऽद्य सुरक्षाबलैः साकं जाते एकस्मिन् संघर्षे 17 संख्यकाः नक्सलवादिनः व्यापादिताः। अस्माकं वार्ताहरः सूचितवान् यत् एतस्मिन् संघर्षे जनपदारक्षितारक्षिबलस्य सैनिकद्वयमपि व्रणितम् अभवत्। व्यापादितेभ्यः नक्सलवादिभ्यः अनेकप्रकारकाणि शस्त्रास्त्राणि आरक्षिभिः समधिगतानि इति वार्ताहरैः सूचितम्। प्रकरणेऽस्मिन् प्रवदता गृहमन्त्रिणा अमितशाहेन स्पष्टीकृतं यत् प्रधानमन्त्रिणः श्रीमता नरेन्द्रमोदिनः नेतृत्वे नक्सलवादस्य शमनाय आगामिनः वर्षस्य मार्चमासान्तं यावत् कालः निर्धारितोऽस्तीति। म्यांमारदेशे भूकम्पेन पीडितानां संख्या सहस्राधिका जाता। ह्यः दुरापन्नायां दुर्घटनायां यत्र भूकम्पस्य रिक्टर स्केल इति स्तरीयः परिमापः 7.7 आसीत्। सैन्य नेतृत्वयुतेन प्रशासनेन स्वकीये वक्तव्ये उक्तं यत् 2,100 जनाः मृताः लब्धाः। 67,300 जनाः व्रणिताः सन्ति। अधिकांशतया जनहानिः भूकम्पकेन्द्रस्य निकटवर्तीनि नगरे माण्डले इत्यत्र अजायत। अपरत्र भारतेन ह्यः आगत भूकम्पस्यानन्तरं म्यांमारदेशं प्रति प्रायः 15 टनमिता मानवीय सहायोद्धार सामग्री सम्प्रेषिता। अभियानमिदं ऑपरेशन ब्रह्मेति संज्ञकमस्ति। भारतीय वायुसेनायाः विमानं हिण्डन वायुसेना विमानपत्तन स्थानकात् सहायतां प्रेषितवत्। सहायोद्धार सामग्रीषु अस्थायी निवास शयनपुट कम्बल भोजन जनरेटर सेट इति विद्युदुत्पादन यन्त्रादीनि आवश्यक वस्तूनि च सन्ति। एतदतिरिच्य आपत् प्रभावितानां जनानां कृते महत्वपूर्ण चिकित्सा सामग्र्यः अपि प्रेष्यन्ते। म्यांमारदेशस्थः भारतीय दूतावासः सक्रियतया अस्यां दुर्घटनायां दृष्टिं ददनस्ति।
प्रधानमन्त्रिणा नरेन्द्र मोदिनापि तत्रस्थेन वरिष्ठाधिकारिणा जनरल मी योंग ह्लेंग इत्यनेन सह संवादो विहितः। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः 11 वादने स्वीये मन की बात इत्येतस्मिन् कार्यक्रमे देशवासिभिः साकं विचारविनिमयं करिष्यति। मन की बात इत्येतस्य मासिक कार्यक्रमस्य इदं 20+100तमं संस्करणं भविष्यति। अस्य कार्यक्रमस्य प्रसारणं आकाशवाणी दूरदर्शनयोः सर्वाभिः वाहिनीभिः भविष्यति। अयं कार्यक्रमः आकाशवाणी दूरदर्शन प्रधानमन्त्री कार्यालय सूचना प्रसारण मन्त्रालयानां यूट्यूब वाहिनीष्वपि द्रष्टुं शक्यते। प्रधानमन्त्रिणः सम्बोधनानन्तरम् अयं कार्यक्रमः क्षेत्रीय भाषासु अपि प्रसारयिष्यते। भारतीयान्तरिक्षानुसन्धान संघटनेन इसरो इत्येतेन 300 मिलि न्यूटन स्टेशनरी प्लाज्मा थ्रस्टर इत्येतस्मिन् 1,000 होरानां जीवन परीक्षणस्य सफल समापनं समुद्घोषितम्। अनेन परीक्षणेन उपग्रहाणां वैद्युतिकीय प्रणोदन प्रणाल्यां सम्मेलने सरलता भविष्यति। इसरो इत्यनुसारम् इदं जीवन परीक्षणं 5.4 किलोवाट परिमितस्य पूर्णशक्तिस्तरे एकस्मिन् कक्षे संस्थापितम् आसीत्, यद्धि अन्तरिक्षस्य निर्वातस्थितीनाम् अनुकरणमपि करोतीति। अथ च इलेक्ट्रोड लाइनर्स इत्येतस्य क्षरणस्य प्रतिसमयं निरीक्षणं भवति स्म। एतदतिरिच्य संघटनं प्रोक्तवत् यत् एतादृशी योजना उपग्रहस्य कक्षाप्रबन्धने महत्वपूर्ण भूमिकां निभालयिष्यति। भारतीय जनता पार्टीति दलस्य राष्ट्रियाध्यक्षः जेपी नड्डाः अद्य दिल्ली प्रदेशीयेन भाजपेति दलेन आयोजिते बिहार दिवस समारोहे सहभागं कृतवान्। एतस्मिन् समारोहे दिल्ली प्रदेशीयः भाजपेति दलाध्यक्षः वीरेन्द्र सचदेवाः, पूर्वाञ्चल मोर्चा दलस्य नेतारः, भाजपेति दलीयाः सांसदाः, विधायकाः च उपस्थिताः समभवन्। स्वकीये अभिभाषणे श्रीनड्डाः न्यगादयत् यत् बिहारराज्ये एनडीए प्रशासनेन जनानां हिताय अनेकानि विकासकार्याणि सम्पादितानि। असौ अग्रे अवोचत् यत् राज्यस्यास्य विभिन्नेषु जनपदेषु चिकित्सकीय महाविद्यालयाः निर्मीयन्ते। एवञ्च राज्यस्य प्रशंसां कुर्वन् उक्तवान् यत् महात्मा गान्धी वर्यस्य सत्याग्रहः, जयप्रकाश नारायण वर्यस्य विविधानि देशहित कार्याचरणानि अभियानान्यपि बिहार प्रदेशादेव समारब्धानि। वाणिज्योद्योग मन्त्री पीयूष गोयलः सुदृढायाः मध्यस्थता प्रणाल्याः आवश्यकतायां बलम् अददात्। श्रीगोयलेन प्रोक्तं यत् मध्यस्थतेति प्रणाली न्यायिक विलम्बस्य न्यूनीकरणदिशि उपयुक्तां भवितुं शक्नोतीति। तेनाद्य यूनियन इंटरनेशनल डेस्क एडवोकेट्स UIA इति सम्मेलने भारतं नूतनं वैश्विक विनिर्माण केन्द्रमिति सत्रावधौ उक्तम्। तेनोक्तं यत् न्यायालयानां मुक्तस्थापनेन भारतस्य वैश्विक विनिर्माण केन्द्रं वृद्धिमवाप्स्यतीति। प्रसंगेऽस्मिन् भाषमाणेन श्रीगोयलेन प्रतिपादितं यत् सम्प्रति राष्ट्रिय जनानां मध्यायुः 3 वर्षाणि अस्ति। अनेन सिद्ध्यति यत् अन्येषां राष्ट्राणां तुलनायां भारतं युवराष्ट्रमस्तीति। IPL इति क्रिकेट स्पर्धा मालिकायाम् अद्य सन्ध्यायाम् अहमदाबाद नगरे गुजरात टाइटन्स दलस्य सामुख्यं मुम्बई इंडियन्स दलेन सह भविष्यति। ह्यः क्रीडितायां क्रिकेट स्पर्धायां चेन्नई सुपर किंग्स दलं रॉयल चैलेंजर्स बेंगलुरू दलेन पराजितम्। अन्ते च मुख्यवार्ताः पुनरेकवारम्। राष्ट्रपति पदासीनया द्रौपदी मुर्मू इत्यनया पर्यावरणं प्रति जागरूकतायै संवेदनशीला जीवनशैली स्वीकरणीयेति सबलं प्रतिपादितम्। छत्तीसगढ़ राज्यस्य सुकमा जनपदे सुरक्षाबलैः सह संघर्षे न्यूनातिन्यूनं 17 माओवादिनः मारिताः। इसरो इत्यनेन संघटनेन स्वकीये 300 मिलि न्यूटन स्टेशनरी प्लाज्मा थ्रस्टर इत्येतस्मिन् 1,000 होरायाः जीवन परीक्षणस्य सफल समापनस्य घोषणा कृता। इति वार्ताः।